नमस्काराः सुहृदः सिद्धान्तकौमुद्याः द्वादिप्रकरणपाठे अद्य चतुरधिकद्विशततमे भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे स्कन्धधातोः रूपाणि निगदितानि किंच वेह स्कन्धेरनिष्ठायां परेश्च इति सूत्रद्वयं व्याख्याय तयोः सूत्रयोः उदाहरणानि अपि प्रदत्तानि। तत्र पूर्वसूत्रं वेह स्कन्धेरनिष्ठायाम् इति अनिष्ठायाम इति पर्युदास बलात् निष्ठा भिन्ने निष्ठा सदृशे अर्थात कृति प्रत्यये एव प्रवर्तते न तु तिङि। तेन विस्कन्दति इत्यत्र न भवति षत्वम्। तस्य उदाहरणं दत्तम् अस्ति विष्कन्ता विस्कन्ता। तत्र त्रिच् प्रत्ययो वर्तते। इदं रूपं लुटि लकारे नास्ति, लुटि लकारे न भवितुम् अर्हति। त्रिच् प्रत्ययान्तं रूपम् अस्ति प्रथमायां विभक्तौ पुल्लिङ्गे एकवचने। तत्र विकल्पेन षत्वं जातम्। अनिष्ठायाम् इत्युक्तेः निष्ठायां प्रत्ययेपि परतः सत्वं न भवति। तेन विस्कन्नः इत्यत्र षत्वं नास्ति इत्यपि उक्तम्। परेश्च इति सूत्रं पृथक् कृतं। तत्र पृथक् सूत्रकरणस्य प्रयोजनं किम् इत्यपि आशङ्क्य समाहितम्। परेश्च इति सूत्रस्य पृथक् आवश्यकता नास्ति। पूर्वसूत्रे एव परि इत्युपसर्गः योजनीयः विपराभ्यां स्कन्धेरनिष्ठायाम् इत्येवं सूत्रं विधातव्यम्। तथा अकृत्वा परेश्च इति पृथक् सूत्रं सूत्रितं। तत् किमर्थं तस्य समाधानं कृतं योग विभागात् अनिष्ठायाम् इति न सम्बध्यते। पूर्वस्मिन् सूत्रे अनिष्ठायाम् इति पदम् अस्ति। तद्बलात् निष्ठा भिन्ने निष्ठा सदृशे अर्थात कृति प्रत्यये एव तत्सूत्रं प्रवर्तते। किन्तु परेश्च इत्यत्र अनिष्ठायाम् इति पदं नानुवर्तते। अतः अस्य सूत्रस्य प्रवृत्तिः निष्ठायाम् अपि भवति किंच तिङि अपि भवति। तदनुसारम् उदाहृतम् अपि परिष्कन्दति परिस्कन्दति तिङि अपि विकल्पेन षत्वं जातम्। एवं निष्ठायां परिष्कर्णः परिस्कन्नः। षत्वपक्षे परिष्कर्णः इति रूपं, षत्वाभावपक्षे परिस्कन्नः इति रूपम्। अग्रे उक्तं षत्वपक्षेण त्वं। यस्मिन् पक्षे सकारस्य मूर्धन्यादेशो भवति तस्मिन् पक्षे तस्मात् षकारात् परस्य ककारेण कवर्गेण व्यवहितस्य ततः परः यः अकारः तेन अटा व्यवहितस्य नकारस्य णत्वमपि भवति। अट्कुवाङ्नुं व्यवायेपि इत्यनेन तस्य णकारस्य योगे परस्य नकारस्य ष्टुत्वेन णकारादेशोऽपि भवति। तेन परिष्कर्णः इति रूपं जायते। षत्वाभावे णत्वं न भवति, णत्वाभावे ष्टुत्वमपि न भवति। अतः परिस्कन्नः इति रूपम्। अत्र पंक्तिरस्ति। सा पंक्तिः इत्थमस्ति न च पदद्वयाश्रयतया बहिरङ्गत्वात् षत्वस्य असिद्धत्वम् इति शङ्का अस्ति। समाधानम् अग्रे लिखितं धातूपसर्गयोः कार्यम् अन्तरङ्गम् इत्यभ्युपगमात्। शंका समाधाने जाते। शंका का वर्तते? भवद्भिः यदुक्तं षत्वपक्षेण त्वं
तन्न युज्यते। कस्मात् न युज्यते? यतो हि षत्वं यद् भवति तत्र पदद्वयं निमित्तं, पदद्वय संबंधी वर्णद्वयं निमित्तं। परिश्च इति सूत्रेण षत्वं भवति, तस्य अर्थः कः अस्ति? परि इति उपसर्गात् परस्य स्कन्देः सकारस्य षत्वं भवति। उदाहरणम् अस्ति परिस्कन्नः। अत्र परि इति एकं पदं, स्कन्नः इति द्वितीयं पदं। तत्र निमित्तं यद् वर्तते परि इति उपसर्गस्थः इण् इकारः, स्थानी च यः वर्तते सः द्वितीयपदस्थः सकारः, स्कन्नः इत्यत्र सकारः। निमित्तं पूर्वस्मिन् पदे वर्तते, स्थानी परस्मिन् पदे वर्तते। अतः षत्वविधिरयं पदद्वय संबंधी वर्णद्वय सापेक्षः वर्तते। पदद्वय संबंधी वर्णद्वय सापेक्षतया अयं विधिः बहिरंगो जातः। कस्य अपेक्षया? णत्वविधेः अपेक्षया। यतो हि णत्वविधिः यः अस्ति तत्र निमित्तस्थानिनौ एकस्मिन्नेव पदे वर्तेते। स्कन्नः इति एकं पदं, तत्रैव षत्वानन्तरं मूर्धन्यः षकारः भवति निमित्तम्। तस्मात् षकारात् परः नकारः भवति स्थानी। तौ निमित्तस्थानिनौ एकपदस्थौ स्तः। अतः निमित्तस्थानिनोः एकपदस्थत्वात् णत्वम् अन्तरङ्गम्। पदद्वय संबंधी वर्णद्वयापेक्षतया षत्वं बहिरङ्गम्। तत्र किं भवति? असिद्धं बहिरङ्गम् अन्तरङ्गे। अन्तरङ्गे कार्ये कर्तव्ये कृतं समकाल प्राप्तं वा बहिरङ्गम् असिद्धम्। अत्र बहिरङ्गं यदस्ति षत्वं तत्पूर्वं कृतम् अस्ति। तत्पूर्वं कृतम् अपि षत्वं बहिरङ्गतया णत्वविधौ असिद्धं भविष्यति। षत्वस्य असिद्धत्वात् षकारः निमित्तम् एव न वर्तते। णत्वशास्त्रदृष्ट्या यदा षत्वम् असिद्धं तदा षकारस्य अविद्यमानतया, निमित्तस्य अविद्यमानतया णत्वं कथं भविष्यति? अतः प्रश्नः ये भवता यदुक्तं षत्वपक्षे णत्वं तत् नैव युज्यते। कस्मात् न युज्यते? तन्न च इति आशंका कृता पदद्वयाश्रयतया बहिरंगत्वात्। पदद्वय सापेक्षतया बहिरंगम अस्ति किं? षत्वम्। अतः षत्वस्य असिद्धत्वं। तत् षत्वं णत्वविधौ णत्वम् अन्तरंगम् अस्ति, तत्र कर्तव्ये असिद्धं भविष्यति। षत्वस्य असिद्धत्वात् षकार रूपात् निमित्तात् परत्वाभावात् नकारस्य णत्वं कथं साधयितुं शक्यते इति प्रश्नः। प्रश्नस्य उत्तरं दत्तं धातूपसर्गयोः कार्यम् अन्तरङ्गम् इत्यभ्युपगमात् सिद्धान्तात्। अयम् अभ्युपगमः, अयं वैयाकरणानां सिद्धान्तः यत् पदद्वय सापेक्षत्वेपि यदि तत् कार्यं धातु निमित्तकम् उपसर्ग निमित्तकं च भवति तर्हि धातुपसर्ग निमित्तकत्वात् तत् कार्यं बहिरंगं न भवति, अपितु अंतरंगमेव भवति। यत् कार्यं धातुपसर्ग निमित्तकं नास्ति तत् कार्यं पदद्वय संबंधी वर्णद्वयापेक्षत्वे बहिरंगं भवितुम् अर्हति। परन्तु
पदद्वय सापेक्षत्वेपि धातुपसर्गनिमित्तकं यत् कार्यम् अस्ति तद् बहिरंगं न भवति, अंतरंगमेव भवति। अतः अत्र षत्वणत्वयोः अंतरंग बहिरंग भावो न कल्पनीयः। तस्मात् षत्वम् असिद्धं न भविष्यति। अतः अणत्व विधिः निःशंकतया कर्तुं शक्यते। धातुपसर्गयोः कार्यम् अंतरंगम् इति यदुच्यते तत्र प्रमाणं किम्? प्रमाणम् अपि किमपि दातव्यम्, उपस्थापयितव्यं। तत्र प्रमाणम् उपस्थाप्यते। पूर्वं धातुरूपसर्गेण युज्यते ततः साधनेन इति भाष्यम्। भगवतः भाष्यकारस्य वचनम् एव परमं प्रमाणम्। किमस्ति भाष्यकारस्य वचनम्? वचनमस्ति पूर्वं धातुः उपसर्गेण युज्यते। धातोः उपसर्गेण सह संबंधः सर्वप्रथमं भवति। साधनिका तु पश्चात् भवति। साधनेन पश्चात् युज्यते। साधनम् अर्थात् कारकम्। अत्र साधन पदं कारकवाची। कारक शब्देन कारकवाची प्रत्ययो ग्राह्यः। धातोः प्रत्ययः उत्पद्यते। तिङ् वा कृत् वा सप्रत्ययः कारकवाची भवति। कश्चन प्रत्ययः कर्तृकारके भवति, कश्चन प्रत्ययः कर्मकारके भवति। कृदादिषु केचन प्रत्ययाः करणे, अधिकरणे इत्यादिषु अन्येषु कारकेषु भवन्ति। तिङः कृतश्च ये प्रत्ययाः सन्ति ते कारकवाचिनः सन्ति। तैः कारकवाचिभिः प्रत्ययैः सह धातोः योगः संबंधः पश्चात् भवति। अर्थात तिङन्त पद सिद्धिः कृदंत रूप प्रातिपदिक सिद्धिर्वा पश्चात् भवति। पूर्वं धातोः उपसर्गेण सह संबंधो जायते। यदा परि इति उपसर्गस्य स्कंद धातुना सह संबंधः प्रथमम् एव जातः तदा तस्मिन्नेव अवसरे षत्वं निर्बाधं संपन्नम्। तदा तु पदद्वयं नास्ति। परि इति पदं वर्तते, परन्तु स्कंद इति तु धातुरेव वर्तते, पदं नास्ति। अतः षत्वविधिः बहिरंगो नास्ति, अंतरंग एव अस्ति। तत्र भाष्यकृत वचनम् एव प्रमाणम्। अतः परं किं प्रमाणं भवितुमर्हति? पूर्वं धातुरूपसर्गेण युज्यते ततः पश्चात् साधनेन इति भाष्यम्। परन्तु अयं व्याकरणशास्त्रे एकः पक्षः। कः? पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन इति। पक्षान्तरम् अपि विद्यते। तत् किं? पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण। पूर्वं धातोः प्रत्ययाः आनेतव्याः, लडादयः लकाराः आनेतव्याः। तेषां स्थाने तिङः आदेशाः कर्तव्याः, तिङन्तपदसिद्धिः कर्तव्या। एवमेव धातोः पूर्वं कृत् प्रत्ययः आनेतव्यः, कृदन्त रूप प्रातिपदिक सिद्धिः कर्तव्या। तस्मात् कृदन्तात् प्रातिपदिकात् स्वादयः विभक्तयः आनेतव्याः, शुबन्त पद सिद्धिः कर्तव्या। तिङन्त पद सिद्धौ जातायां, कृदंत प्रकृतिक सुबंत पद सिद्धौ जातायां पश्चात् उपसर्गेण योगो विधातव्यः। अस्मिन् पक्षे तु किं भवति? पदद्वय निमित्त वर्णद्वय सापेक्षतया बहिरंगत्वं जायते एव। तदा किं भविष्यति? तत्र उच्यते अस्मिन् पक्षे तु अणत्वं न भवितुम् अर्हति। पूर्वं साधनेन इति मतान्तरे तु न अणत्वम्। अस्मिन् पक्षे षत्वस्य बहिरंगतया असिद्धत्वात्
षकारात् परत्वाभावात् नकारस्य णत्वं न भवति। अतः परिष्कन्नः इत्येव रूपं भवति। एवं प्रकारेण परेश्च इति उदाहरणे परिष्करणः परिष्कन्नः इत्यत्र या शंका उत्थापिता तस्याः समाधानम् अपि आचार्येण विहितं। शंका समाधाने संजाते मन्ये अस्याः पंक्तेः आशयः भवद्भिः अवगतः भवेदेव। अतः अग्रे ग्रन्थः पठनीयः। अग्रे चलामः। अग्रे अस्ति यभ मैथुने। यभ धातुः वर्तते भकारान्तः मैथुने अर्थे। परस्मैपदी वर्तते। अयं धातुः अनिट् वर्तते। अनिट् कारिकासु अस्य पाठो वर्तते। स्मर्यते? कुत्र पाठः अस्ति यभ धातुः? यभ रभ यभ रभ लभ गमनम यमो रमि। यभ रभ लभ गमनम यमो रमि। भकारान्तेषु त्रयः एव धातवः सन्ति अनिटः। यभ रभ लभ। रभ लभौ पूर्वम् उक्तौ, यभ इदानीम् अत्र आगताः। त्रयः अपि भकारान्ताः अनिट्काः समागताः। यभ धातोः रूपाणि लटि लकारे यभति यभतः यभन्ति यभसि यभथः यभथ यभामि यभावः यभामः। लिटि लकारे ययाभ ये भतुः ये भुः ये भिथ ययब्ध। थलि एकाच उपदेशेन उदात्तात् इति इडागम निषेधे क्रादिनियमेन इडागमे प्राप्ते पुनः धातोः अकारवत्वात् उपदेशे त्वतः इति निषेधे प्राप्ते। ततः भारद्वाज नियमेन ऋडितो भारद्वाजस्य इति नियमेन ऋदन्तादेव थलो नेट् भारद्वाजस्य मतेन अन्येभ्यस्तु भवत्येव। ऋदन्त भिन्नः अयं धातुः यव धातुः तस्मात् परस्य थलः भारद्वाज मतेन इडागमो भवति अन्य मतेन न भवति। तेन विकल्पः सिद्ध्यति। इडागम पक्षे थलि च सेटि इति यत्वाभ्यास लोपो भवतः तेन रूपं भवति ये भिथ। इडागमाभावे थलि च सेटि इति सूत्रम् अपि न प्रवर्तते। यत्वाभ्यास लोपो न भवतः तेन यभ थ भकारात् परस्य थकारस्य धकारादेशो भवति। झषस्तथोर्धोधः इति सूत्रेण धकारे किं रूपं जातं? यभ ध। भकारस्य जस्त्वं जायते। झलां झष झषि भकारस्य जस्त्वं बकारः वर्ग तृतीयः तेन रूपं सिद्धं ययब्धा रूपद्वयं ये भिथ ययब्ध। अग्रे ये भथुः ये भ ययाभ ययभ ये भीम ये भिव ये भीम वमयोः नित्यं क्रादिनियमेन इडागमो भवति। लुडादिषु अन्येषु लकारेषु इडागमो न भविष्यति। लुटि लकारे रूपाणि यब्धा यब्धारौ यब्धारः यब्धासि यब्धास्थः यब्धास्थः यब्धास्मि यब्धास्वः यब्धास्मः। यथैव ययब्ध इत्यत्र प्रक्रिया तथैव अत्रापि भकारात् परस्य तासः तकारस्य धत्वं भकारस्य जस्त्वं बकारः। लृटि लकारे भकारस्य चर्त्वं भविष्यति। से परे सकारे परे भकारस्य चर्त्वं पकारो भविष्यति खरि च। तेन रूपाणि भवन्ति यप्स्यति यप्स्यतः यप्स्यन्ति यप्स्यसि यप्स्यथः यप्स्यथ यप्स्यामि यप्स्यावः यप्स्यामः। रूपाणि लिखितानि सन्ति अत्र। लिटि लकारे मध्यम पुरुषैकवचने ये भिथ ययब्ध इति रूपद्वयं।
लुटि यबधा लृटि यप्स्यति। अग्रे लोटि यभतु यभतात यभताम यभन्तु यभ यभतात यभतम यभत यभानि यभाव यभाम। लङि अयभत अयभताम अयभन अयभः अयभतम अयभत अयभम अयभाव अयभाम। विधिलिंगि यभेत यभेताम यभेयुः यभेः यभेतम यभेत यभेयम यभेव यभेम। आशीर्लिंगि यभ्यात यभ्यास्ताम यभ्यासुः यभ्याः यभ्यास्तम यभ्यास्त यभ्यासम यभ्यास्व यभ्यास्म। लुङि हलंत लक्षणा वृद्धिर्भविष्यति सिचि परे भकारस्य चर्त्वेन पकारो भविष्यति तेन रूपाणि भवन्ति। अयाप्सित अयाब्धाम अयाप्सुः अयाप्सि अयाब्धम अयाब्ध अयाप्सम अयाप्स्व अयाप्स्म। लृङि अयप्स्यत अयप्स्यताम अयप्स्यन् अयप्स्यः अयप्स्यतम अयप्स्यत अयप्स्यम अयप्स्याव अयप्स्याम। णम धातुः वर्तते प्रहुवत्वे शब्दे च अर्थे। प्रहुवत्वं नम्री भावः। अणोपदेशो धातुः वर्तते णकारस्य अणो नः इति नकारो भवति। नत्वे कृते नम धातुः जायते तस्य रूपाणि लटि लकारे नमति नमतः नमन्ति नमसि नमथः नमतः नमामि नमावः नमावः। अस्य लकारस्य प्रयोगः प्राचुर्येण संस्कृत साहित्ये वर्तते यत्र तत्र सर्वत्र। नमामि रामं रघुवंशनाथं नमामि शमीशान निर्वाण रूपम। कर्पूरगौरम इति पद्येपि अंतिमं चरणं भवं भवानी सहितं नमामि। नमामि गंगे तव पादपङ्कजम्। अस्माकं गुरुचरणानां पद्यं वर्तते श्रुतिस्मृति प्रबंध संधि सिंधु मंथनोद्भटम निगीर्ण मोह कालकूट टंक कंठ कंटकम विसृष्ट सृष्टि भीघटम व्यपेत बंध तिक्पटम गुरुम शतम नमामि तम सुधांशु चूड शंकरम। अपरस्मिन् पद्ये वारचतुष्टयम नमामि इति पदं प्रयुक्तम। नमामि सीतां मिथिला प्रसूतां नमामि रामं रघुवंशनाथं नमामि कृष्णं यदुवंशचंद्रं नमामि राधां ब्रजधाम सिद्धां। नमामि नमामि प्रयोग गुरुचरणानां पद्यं वर्तते त्रिपथगा काव्ये। लटि रूपाणि युक्तानि लिटि ननाम नेमतुः नेमुः नेमिथ ननन्थ। अयमपि धातुः अनिट् वर्तते। अनिट्त्वात् थलि भारद्वाज नियमेन इडागम विकल्पो भवति। इडागम पक्षे हेत्वाभ्यास लोपो नेमिथ इडागमाभावे हेत्वाभ्यास लोपयोः अभावः। न नम थ मकारस्य अनुस्वारः अनुस्वारस्य परसवर्णः मकारः। मकारस्य अनुस्वारः अनुस्वारस्य परसवर्णः नकारः। परः वर्तते थकारः। थकारस्य सवर्णः तवर्ग पंचमः नकारः। ननन्थ इति रूपं जायते। ननन्थ। अग्रे नेमथुः नेम ननाम ननम नेमिव नेमिम। लुटि नन्ता नन्तारो नन्तारः नन्तासि नन्तास्थः नन्तास्थ नन्तास्मि नन्तास्वः नन्तास्मः। लृटि नंस्यति नंस्यतः नंस्यन्ति नंस्यसि नंस्यथः नंस्यतः नंस्यामि नंस्यावः नंस्यामः। लोटि नमतु नमतात नमतां नमन्तु नम नमतात नमतं नमत नमानि नमाव नमाम। लङि अनमत अनमताम अनमन अनमः अनमतम अनमता अनमम अनमाव अनमाम। विधिलिंगि नमेत नमेताम नमेयुः नमेः नमेतम नमेत नमेयम नमेव नमेम। लकारार्थ प्रकरणे हेतु हेतु मतोर्लिंग इति सूत्रस्य उदाहरणम् अस्ति। कृष्णं नमेत् चेत् सुखं यायात्। नमेत् इति विधिलिंगः प्रयोगः वर्तते। लुङि
यमरम नमातां सक्च इति सूत्रेण धातोः सगागमो भवति, सिचः इडागमोऽपि भवति, तेन रूपाणि भवन्ति अनंसीत्, अनंशिष्टाङ्, अनंशिशुः, अनंशीः, अनंशिष्टम्, अनंशिष्ट, अनंशिषम्, अनंशिष्व, अनंशिष्म, दृङि अनंस्यत्, अनंस्यताम्, अनंस्यन्, अनंस्यः, अनंस्यतम्, अनंस्यता, अनंस्यम्, अनंस्याव, अनंस्याम भवतु। नम धातोः रूपाणि पूर्णानि। अत्रैव पाठविरामो जायते। ओम शांति शांति शांति।